आपका अटका हुआ पैसा तुरंत वापस आएगा, क्योंकि धनदात्री माँ लक्ष्मी का यह ऐसा चमत्कारी महामंत्र है जिसकी ध्वनि से रुके हुए धन के मार्ग खुल जाते हैं और समस्त अटकी संपदा खुद आपके तिजोरी की ओर खींची चली आती है। इसके लिए आपको सिर्फ इस मंत्र को सुन लेना है या अपने घर में बजाकर रख देना है। जैसा कि शास्त्रों में माँ लक्ष्मी को पद्मासनाथाम सदा सौख्य रूपाम यानी कमल पर विराजित सुख का स्वरूप कहा गया है। भक्तों, यह मंत्र माँ लक्ष्मी के उस रूप का आह्वान करता है जो सर्व संपत्ति देवी यानी समस्त संपदा की देवी हैं और जो अपने भक्तों के रुके हुए कार्यों को सिद्ध करती हैं। ये मंत्र इतना शक्तिशाली है कि इसकी ध्वनि से धन की ऊर्जा घर के कोने कोने में भर जाती है। जिस घर में ये मंत्र बजता है वहाँ का न तो पैसा किसी के पास फंसता है और न ही दुर्भाग्य आता है, क्योंकि इस महामंत्र में स्थगित वित्तस्य प्राप्तिंच और क्षिप्रम क्षिप्रम में सर्वम मम धनम संचयम शीघ्रम आदिश आदिश का आदेश है। इसका अर्थ है कि माँ लक्ष्मी की ऊर्जा अटके धन को शक्तिशाली आकर्षण से आपकी तिजोरी में तत्काल जमा करने का आदेश देती है, जिससे किसी के पास आपका अटका हुआ धन दौलत पैसा तुरंत आपको वापस मिलता है। तो अब आप भी तैयार हो जाइए, क्योंकि अब आपके जीवन में भी धन आने वाली है। अगर आप जीवन भर धन दौलत से परिपूर्ण रहना चाहते हैं तो नियम अनुसार इस मंत्र उच्चारण पाठ को कम से कम 21 दिन सच्ची श्रद्धा से संख्या के अनुसार पूरा 108 बार सुनिए और अपने घर में बजाइए। पहले ही दिन से आपका जीवन खुशहाल होने लगेगा। भक्तों, धनदात्री माँ लक्ष्मी की कृपा आपको अभी से प्राप्त होने लगेगी। धनदात्री त्वां सर्वसंपत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम क्षिप्रम मे सर्वमम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। धनदात्री त्वां सर्वसंपत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम क्षिप्रम मे सर्वमम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। धनदात्री त्वां सर्वसंपत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम क्षिप्रम मे सर्वमम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। धनदात्री त्वां सर्वसंपत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम क्षिप्रम मे सर्वमम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। धनदात्री त्वां सर्वसंपत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम क्षिप्रम मे सर्वमम धनम संचयम शीघ्रम आदिश आदिश स्वाहा।
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वमम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं
नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम्
स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवितस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं
नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयं शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ
श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपासिन्धुं वित्तप्राप्ति फलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकल संपदां स्थगित वित्तस्य प्राप्तिं च क्षिप्रं मे सर्व मम धनं संचयं शीघ्रम् आदिश स्वाहा।
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषमुकृपासिन्धुमुवितप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वमम धनं सञ्चयं शीघ्रम् आदिश स्वाहा
धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं
नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम् स्थगितवित्तस्य प्राप्तिं च क्षिप्रं मे सर्वं मम धनं सञ्चयम् शीघ्रम् आदिश स्वाहा धनदात्री त्वां सर्वसम्पत्तिदेवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषकृपासिन्धुं वित्तप्राप्तिफलदात्रीं नमामि देवीं शीघ्राकर्षकारिणीम् ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः सकलसम्पदाम्
स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्व मम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। धनदात्री त्वां सर्वसम्पत्ति देवीं पद्मासनाथां सदा सौख्यरूपाम् अशेषं कृपा सिन्धुं वित्त प्राप्ति फलदात्रीं नमामि देवीं शीघ्र आकर्षकारिणीम्। ॐ श्रीं ह्रीं ऐं क्लीं कमलवासिन्यै नमः। सकल संपदाम् स्थगित वित्तस्य प्राप्तिं च क्षिप्रम मे सर्व मम धनम संचयम शीघ्रम आदिश आदिश स्वाहा। अगर आपको ये मंत्र प्रभावशाली लगा हो तो वीडियो को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी बजाना न भूलें। धैर्य के साथ मां लक्ष्मी पर भरोसा रखें और सही कर्म करते रहें। आपके जीवन में देवी लक्ष्मी अटके धन की वर्षा शीघ्र करेंगी भक्तों।